सेयम् उत्तराखण्डस्य देवभूमिः, या मध्ये हिमालयं प्रसृतैः देवदारुपर्णसूच्यादिदुर्लभवनस्पतिभिर्युतेषु सुन्दरविशालकाननेषु राराष्टि। क्वचित् इहैकत्र हिमालयस्य उन्नततुङ्गेषु प्रसृतानि हिमास्तरणानि पर्वतानां च मध्ये विराजमानानि हरितघासयुतानि समतलक्षेत्राणि बुग्याल इति चित्तं चरीकृष्यन्ते। अपरत्र चोपत्यकाभ्यः प्रवहन्त्यः चञ्चलाः नद्यः जीवनस्य प्रगतेः समयस्य च महत्त्वम् अनुभावयन्ति। क्षेत्रमिदं न केवलं स्वप्राकृतिकसौन्दर्यमादाय अपितु देवसंस्कृतिं संस्कृतं चादाय अखिलेऽपि जगति अद्वितीयं स्थानं भजते। पञ्च बद्रीस्थानानि, पञ्च केदारस्थानानि, पञ्चानां प्रयागाणां च सङ्गमः उत्तराखण्डं देवभूमित्वं प्रापयन्ति। उक्तं च पुराणेषु बहूनि सन्ति तीर्थानि दिवि भूमौ रसातले, बदरीसदृशं तीर्थं न भूतो न भविष्यति। उत्तराखण्डराज्ये सन्त्यनेकस्मिन् संस्कृतक्षेत्रे देवप्रयागः इति विशिष्टं संस्कृतक्षेत्रं समुद्रतलात् 2700 पदानाम् इत्येतावति उत्स्राये उपराष्ट्रीयराजमार्गं ऋषिकेशतः 70 किलोमीटर् इत्येतावत् दूरे स्थितोऽस्ति। अस्मिन् क्षेत्रे गौमुखात् 15 कलाभिः संयुक्तायाः भागीरथ्याः कलकलेति ध्वनिं कुर्वत्याः अलकपुर्याः श्रीबद्रीनारायणस्य श्रीचरणाभ्याम् अवतरन्त्याः अलकनन्दायाः च सङ्गमः अस्ति। इमाः 16 कलाभिः पूर्णाः सत्यः एतत् स्थानं च पवित्रीकुर्वत्यः गङ्गारूपम् अवधार्य अग्रे प्रवाहमाना भवन्ति। पूर्वदिशः नृसिंहाचलः, पश्चिमदिशः दशरथाचलः, उत्तरदिशश्च गृध्राचलः मातरं गङ्गां मार्गं दर्शयन्त सर्वदिक्सङ्गमं च तूष्णीकाः अवलोकयन्त इव भान्ति। गृध्राचले विराजमानः भगवान् श्रीरघुनाथः, यः त्रेतायुगे रावणाद्यसुरान् संहृत्य ब्रह्महत्यादोषवारणार्थम् इह तपः कर्तुम् आजगाम। अद्यापि भगवान् रघुनाथः भक्तेभ्यः स्वदर्शनं प्रदाय तेषां मनः कामनाः पूरयति। प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनं। प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनं। शब्दपुष्पैराचरामः, शब्दपुष्पैराचरामः श्रीमतामभिनन्दनं। प्रणति भावैर्व्याहरामः स्वागतं। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। देवप्रयागे अनौपचारिकरूपेण 62-अष्टादशशततमे वर्षे संस्कृतमहाविद्यालयस्य स्थापना स्थानीयजनानां सहयोगेनाभूत्। 890-तमे वर्षे श्रीरघुनाथकीर्ति आदर्श संस्कृतमहाविद्यालयस्य स्थापना समभूत्। महाविद्यालयस्यास्य स्थापनायाम् एतेषां महापुरुषाणां महद्योगदानं वर्तते। तद्यथा महाराजा कीर्तिशाहः, आचार्य मुकुंद दैवज्ञः, पंडित नरहरि शास्त्री, पंडित महीधर डंगवालः, पंडित वृंदावन ध्यानी, आचार्य चक्रधर जोशी, पंडित मुरलीधर शास्त्री, आचार्य जितेंद्र भारतीयः, पंडित बालकृष्ण भट्टः, डॉक्टर शशिधर शर्मा, पंडित हरिवंश शास्त्री, पंडित जीवराम कोटियालः, पंडित विश्वनाथ भट्टः, पंडित बैजराम जोशी,
आचार्य विद्याधर जोशी, पंडित बिहारी लाल चक्रवर्ती, पंडित कुशलानंद ध्यानी, पंडित सत्यनारायण शास्त्री, पंडित भवानी दत्त भट्टः, आचार्य कैलाश चंद्र ध्यानी। नमांसि। उत्तराखंड राज्यस्य अत्यंत प्राचीनतम महाविद्यालयस्य अधिग्रहणात् अयं श्री रघुनाथकीर्ति परिसरः समुत्पन्नो वर्तते। अस्मिन् परिसरे दशाधिकाः विद्याशाखाः वर्तन्ते। बहुभ्यः राज्येभ्यः छात्राः अत्र पठन्ति। एवं वर्तमानकाले एकः वैदेशिकः छात्रोऽपि अत्र अध्ययनरतोऽस्ति। आगामिनि काले अस्य परिसरस्य दिव्यं स्वरूपं भविष्यति। एवं योगविज्ञाने च बहुधा पाठ्यक्रमाणां प्रारम्भोऽपि भविष्यति। डिजिटल् माध्यमेनैव आदानप्रदानादिकं सर्वम् अधुना विधीयते। आगामिनि काले पर्यावरणं मनसि निधाय ग्रीन् आडिट्, एन्विरान्मेण्टल् आडिट् इत्यादिषु यथा सूचनाः प्राप्ताः वर्तन्ते तेषाम् अनुपालनमपि अत्र भविष्यति। वर्तमानकाले अभिनवकार्यक्रमरूपेण नमामि गङ्गे इत्यस्मिन् कार्यक्रमे अस्मदीयाः छात्राः प्रतिशुक्रवासरं तत्र गङ्गायाः स्वच्छताकार्यक्रमे भागं गृह्णन्ति। एवं तत्र गङ्गा आरती इत्यस्यापि कार्यक्रमस्य आयोजनं कुर्वन्ति। आगामिनि काले वनविभागेन सह वनविकासाय एवं अत्रत्य परम्परायाः विकासाय एवं अत्रत्य छात्राणां संस्कृत अध्ययनं प्रति आकर्षणाय च विविधाः कार्यक्रमाः आयोजिताः भविष्यन्ति। अधुना सार्धशताधिकाः छात्राः अत्र विद्यन्ते। एवं अत्रत्य कर्मचारिणाम्, अत्रत्य अध्यापकानां समेषां च युगपत् एवं प्रयासः वर्तते यदागामिनि वर्षे 300 छात्राः अत्र प्रवेशं स्वीकुर्युः। एवं उत्तराखण्डस्यैव न अपि तु समग्रस्य भारतस्य अध्ययनकेन्द्ररूपेण यादृशी स्थितिः देवप्रयाग प्रान्तस्य आसीत् सा स्थितिः पुनः एकवारं यथा सम्मुखमायास्यति तथा प्रयासो विधास्यते। 150 वर्षेभ्यः प्रागत्र ये विद्वांसः आसन् येषां तपसा अत्र श्री रघुनाथकीर्ति आदर्श संस्कृत महाविद्यालयस्य प्रारम्भो जातः। तेषां समेषामपि तपस्विनां या आकाङ्क्षा वर्तते तस्याः आकाङ्क्षायाः परिपूर्त्यर्थं वयं सर्वेपि कटिबद्धाः स्मः। केंद्रीय संस्कृत विद्यालय के उत्तराखंड में अवस्थित रघुनाथ कीर्ति परिसर जो कि देवप्रयाग के पवित्र स्थान पर अवस्थित है, तो ये एक महत्वपूर्ण शिक्षण संस्थान है। ये संस्कृत के माध्यम से बच्चों को अपना करियर बनाने और देवभूमि में संस्कृत के प्रचार प्रसार या उसे स्प्रेड करने में एक महत्वपूर्ण भूमिका निभा रहा है। आगामी जून माह में इस परिसर को या इस संस्थान को 7 वर्ष पूरे हो रहे और ये पलायन जैसी समस्याओं या वैदिक संस्कृति, संस्कृत आधारित शिक्षा और उसके माध्यम से बच्चों को एम्प्लॉयमेंट जनरेशन के लिए एक बड़ी मदद दे रहा है और ये हम सभी लोगों के लिए हर्ष का विषय है। विश्वविद्यालयस्य कुलपतयः आचार्य श्रीनिवास वरखेड़ी वर्याः प्रथमं विश्वयोगदिवससन्दर्भे परिसरं समागताः सर्वैः सह योगाभ्यासे भागं जगृहुः। छात्राः पाठ्यक्रमान्तर्गतं प्रतियोगितानिमित्तं च योगाभ्यासमन्दिरे योगम् अभ्यसन्ति। ध्यानप्रक्रियायामपि भागं गृह्णन्ति।
परिसरस्य पाठ्यक्रमः पूर्णतः NEP 2020 इत्यस्य पाठ्यक्रमेण सम्बद्धमस्ति, यश्च छात्रान् विविधेषु क्षेत्रेषु नैपुण्यवतः करोति। इह 10 विद्याशाखाः विद्यन्ते। डॉक्टर दिनेश चंद्र पाण्डेयः साहित्य विद्याशाखायां सहायकाचार्यत्वेन कार्यं करोमि। केयूराणि न भूषयन्ति पुरुषम् आरारचन्द्रोज्ज्वला। मैं डॉक्टर वीरेंद्र सिंह बरतवाल हूँ और यहाँ हिंदी भाषा पढ़ाता हूँ। आज का हमारा जो विषय है कबीर पर ही केंद्रित है। वो एक प्रकार से अवतारी पुरुष थे, वो देवता लौकिक देवता थे, जैसे श्री कृष्ण हो गए, राम हो गए। नमो नमः। मैं डॉक्टर अरविंद सिंह गौर इस परिसर में इतिहास विषय पढ़ाता हूँ। इतिहास विषय समकालिक ज्ञान प्रणाली एवं मानव शास्त्र विद्या स्थान के अंतर्गत सामाजिक विज्ञान विद्या शाखा में समावेशित है। करणम नाम किम? साधकतमं करणम। अहं जनार्दन सुवेदी नाम न्याय विद्याशाखायां कार्यरतो अस्मि। प्रश्नः भवति तत्र उच्यते अनुपलब्धौ योग्यता च तर्किता प्रतियोगिसत्व प्रसन्जित प्रतियोगिकत्वम्। सुशील प्रसादोऽहम् अत्र अहं साहित्य विषयं पाठयामि। यावत् श्री रघुनाथस्य कीर्तिर्भुवनभासिनी तावत् श्री रघुनाथस्य कीर्तिविद्यालयो लसेत्। नमो नमः। I am Dr. Avdesh Bijilwan, working as an assistant professor, Department of English, School of Language, Literature and Culture. The department is working for the enrichment of English written and verbal communication. It is helping the students to expand their knowledge of Shastras and traditional learnings that students can make a positive mark on the global platforms. परिसरेऽस्मिन् परम्परागताधुनिकशिक्षयोः सम्मिश्रणं दृश्यते। परम्परागतवैदिकशिक्षया सहैव सङ्गणकेतिहासाङ्ग्लादिविषयेष्वपि समानदक्षतां नैरन्तर्येण प्रापयितुं च प्रयासाः विधीयन्ते। नमो नमः। I am Pankaj Kotiyal, one of the faculty member of School of Multidisciplinary Science and Technology, Department of Computer Science and Natural Language Processing. In new education policy and student-centric approach with ICT, we have multiple courses like hardware, software, web programming, mobile techniques and many more in this section. नमो नमः। अहमस्मि डॉक्टर शैलेन्द्र प्रसाद उनियालः। लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ वियातं शिशनन्निखाणामुं महीखाणा सर्वलोकं महीखाणा। अनेन मंत्रेण श्रीफलस्य स्थापनं कलशे भवति। अंकुरवत्सनामधेयं पुरुषः अहम् इह वेदांग एवं वैदिक विज्ञान विद्यास्थानांतर्गत वेद कर्मकांड पौरोहित्य विद्याशाखायाम् अध्याप्यमानः अस्मि। श्रुवः पुल्लिंगे, श्रुक् स्त्रीलिंगे। ये साक्षात् अग्निशलाकया वा कर्पूरेण वा अग्नेः ज्वलनं न कुर्वन्ति। अस्यैव अग्नेः तैः उपयोगः क्रियते। आस्मिन् हव्याजुहोतना
छात्राणां कौशलस्य व्यावहारिकज्ञानविद्यर्थम् अतिरिक्ताः गतिविधयः सञ्चाल्यन्ते याभिः सर्वात्मना छात्राणां विकासो भवति। परिसरे छात्रावासे 73,500 छात्राणां कृते आवासव्यवस्था कल्पिता वर्तते। छात्रावासीयाणां छात्राणां कृते 8 भवनानि विद्यन्ते। तेषु 4 भवनानि बालिकानां कृते तथा च 4 भवनानि बालकानां कृते वर्तन्ते। वैदेशिकानां छात्राणां कृते अपि अन्ताराष्ट्रिय छात्रावासः विद्यते। दिव्यांगानां कृते अपेक्षिताः सुविधाः विद्यन्ते। समेषाम् अध्यापकानां कर्मकराणां च कृते परिसरे वासार्थं भवनानि विद्यन्ते। स्थानीय शैत्यवातावरणं दृष्ट्वा प्राकृतिक ऊर्जायाः सदुपयोगं कृत्वा उष्णजलस्य कृते सोलर वाटर हीटर एवं च पेयजलस्य कृते वाटर कूलर व्यवस्था सर्वेषु छात्रावासेषु विद्यते। प्राकृतिक सुषमा विभूषिते परिसरे छात्राणां कृते विशालं क्रीडाङ्गणं निर्मितमस्ति, यत्र छात्राः सोत्साहेन क्रीडन्ति। यत्र शारीरिकक्रीडासु हस्तकन्दुकं, बैडमिण्टन्, कबड्डी, मल्लयुद्धं प्रतिदिनं शिक्ष्यते। अपि च बौद्धिकप्रतियोगितासु चतुरङ्गः, कैरम् इत्यादयः क्रीडाः क्रीडन्ति। छात्रावासे विशालभोजनालयः वर्तते, यत्र सर्वे परिसरीयच्छात्राः भोजनात् प्राक् शब्दरूपधातुपाठमन्त्रोच्चारणपुरस्सरं भोजनं कुर्वन्ति। भोजनव्यवस्थायाः कृते सहकारी समितिः वर्तते। तस्याः समितेः सञ्चालनं छात्राः एव कुर्वन्ति, येन छात्रेषु प्रबन्धनस्य दार्ढ्यमायाति। संयुक्तराष्ट्रद्वारा 23,200 वर्षः मिलेट् स्थूलान्नवर्षत्वेन घोषितः वर्तते। एतन्मनसि निधाय भोजने स्थूलान्न इत्यस्य प्रयोगः आधिक्येन क्रियते। स्वच्छ भारताभियानान्तर्गतं भोजनालये पॉलीथीन इति निषिध्य स्थानीयरूपेण प्रकृतिप्रदत्तसाधनानां यथा मालूवृक्षस्य पत्राणाम् उपयोगः क्रियते। मैं तो उत्तराखंड के लोगों से, यहाँ के छात्र छात्राओं से अपील करूँगा कि आप लोग हरिद्वार, ऋषिकेश या चंडीगढ़ या तमाम ऐसे शहरों की ओर भाग रहे हैं, तो अभी मैं यहाँ पे देखता हूँ कि मध्य प्रदेश के बच्चे हैं, राजस्थान के हैं, दिल्ली के हैं और चंडीगढ़ के हैं, तमाम प्रांतों से, लखनऊ से हैं, मध्य प्रदेश से हैं, तमाम प्रांतों से यहाँ पे बच्चे पढ़ने के लिए आ रहे हैं। तो मुझे लगता है कि उन्होंने कुछ सोचा होगा और अपना भविष्य जाना होगा कि हमारा भविष्य देवप्रयाग विश्वविद्यालय में सुरक्षित है, तभी वो यहाँ आए हैं। और यहाँ के लड़के या यहाँ की लड़कियाँ इसके बारे में नहीं सोच रहे हैं। मैं तो आप लोगों से अपील करूँगा कि आप लोग यहाँ पर आकर के कभी इस विश्वविद्यालय का भ्रमण करें। इस तपोभूमि में, इस पवित्र धार्मिक स्थल पर, इस विश्वविद्यालय में आकर आप गौरवान्वित होंगे कि हमें ऐसी जगह पे पढ़ने का मौका मिल रहा है। इन्हीं शब्दों के साथ आप सब लोगों से मैं पुनः यही अपील करूंगा और यही अपेक्षा रखूंगा कि आप इस विश्वविद्यालय का नाम रोशन करेंगे। इन्हीं शब्दों के साथ मैं कृष्णकांत कोटियाल, नगर पालिका अध्यक्ष देवप्रयाग और पूर्व में इस विद्यालय का प्रबंधक, धन्यवाद। मेरा बेटा प्रियक पंच भैया यहाँ इसमें केंद्रीय संस्कृत विश्वविद्यालय में श्री रघुनाथ कीर्ति परिसर देवप्रयाग में
विगत 5 सालों से अध्ययनरत है। अत्र एकः विशालग्रन्थालयः वेदः पुराणानि ज्योतिषं दर्शनानि इत्यादि संवलितस्य पौराणिकज्ञानस्य संरक्षणं कुर्वन् इंग्लिश नॉवेल्स, ऑटोबायोग्राफीज, रिसर्च पेपर्स, वेस्टर्न फिलॉसफी, कंप्यूटर साइंस इत्यादीन् आधुनिकविषयांश्चापि क्रोडीकुर्वन् राजते। The campus library was started with the establishment of this campus on 16th June 2016. Initially, the campus library was started with 1800 books acquired from the Sanskrit Mahavidyalaya, Devprayag. Our campus library is fully automated and all the routine works of the library is performed with the integrated library management software. There is a facility of e-resources as well as the reading room in the campus library. User can access e-books and other e-resources available in the reading room of the campus library. मम नाम भक्त क्रिस्टियन्। अहं जर्मनी देशतः आगतवान्। मम विषयः व्याकरणं। प्रश्नः अस्ति किमर्थम् अहम् अत्रैव आगतवान्। तर्हि अहम् उत्तरं ददामि। अहम् अस्मिन् विश्वविद्यालये संस्कृतस्य ज्ञानार्थम् आगतवान्। वयं जानीमः वर्तमाने समये बहवः क्लेशाः सन्ति, बहवः दोषाः सन्ति। श्रीमद्भागवते उक्तवान् खलिदोषनिधेरजन्, बहवः दोषाः सन्ति, किन्तु आधुनिकसमाजस्य पार्श्वे परिशोधनं सम्यक्तः नास्ति, किन्तु वेदे तस्य परिशोधनं दृश्यते। अतः वेदस्य ज्ञानम् अतीव आवश्यकं। तस्मात् कारणात् अहम् अत्रैव संस्कृतस्य ज्ञानार्थम् आगतवान्। Here in Uttarakhand we are blessed with very pure air, with very pure water, and also there is not so much garbage lying around. So that environment is very conducive. It gives us a peaceful mind, and a peaceful mind is very much needed to study. Krishna also says in Bhagavad Gita, Sattvat sanjayate jnanam. When there is sattva gun, then jnana comes, knowledge comes. In the mode of passion, rajagun and tamagun, one will have difficulty developing a taste for knowledge. So that's why this institution or this campus, Sri Raghunath Kirti campus, is in a very good environment, very conducive to study because the mind is peaceful and we can have support to develop the mode of goodness which helps us to study. This place, this Sangam is so powerful, the Skanda Purana states that simply by having the darshan of the Sangam, the Brahmahatya or the sin, the papa, the killing of a Brahmana will be destroyed. This is the power of the Sangam. Simply by looking, our sins are destroyed. So these are some aspects why actually this is a very spiritual place and people who are interested in spirituality and at the same time they can study here. So this is a very golden opportunity for these kind of people. परिसरेणानेन साहित्य संगीत कलासु नैपुण्यावाप्तये कलारञ्जनी परिषदा रंगमञ्चस्य च प्रशिक्षणं प्रदीयते यत्राभिनयः त्रिविध संगीत कला अपि प्रशिक्ष्यन्ते। हरि ओम नमो नमः। ये छात्राः सन्ति अत्र आगच्छन्तु, एकवारम् अत्र अध्ययनं सम्यक्तया कुर्वन्तु। नमस्कारः, अहमस्मि हरिश्चन्द्र डङ्गवालः, केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्री रघुनाथकीर्तिपरिषस्य पूर्वशोधछात्रोऽस्मि। अस्य परिसरस्य शैक्षिकवातावरणं सुसङ्गठितं सुव्यवस्थितं क्रमबद्धरूपं च वर्तते। अस्मिन् शैक्षिकवातावरणेपि मया
प्रतियोगिपरीक्षायाः सज्जा कृता अस्ति। अहं सम्प्रति राजकीय उच्चतरमाध्यमिकविद्यालये पनेठी बनगढ़ इति विद्यालये कार्यरतोऽस्मि। नमो नमः। अहं डॉक्टर सुरेश शर्मा ज्योतिषविद्याशाखायां प्राध्यापकरूपेण कार्यरतो अस्मि। ज्योतिषविद्याशाखायां प्राक्शास्त्री, शास्त्री, आचार्यश्चेति शैक्षिकपाठ्यक्रमेषु सिद्धान्तज्योतिषफलितज्योतिषविषययोः अध्यापनं मुख्यविषयरूपेण भवति। विद्याशाखायाः प्रमुखोद्देश्यं वर्तते भारतीयज्ञानविज्ञानपरम्परायाः संरक्षणं संवर्धनं च। परिसरीयकार्यक्रमेषु आर्षपरम्परायां शास्त्रार्थः, संस्कृतसम्भाषणं, शास्त्रसञ्जीवनी, सुभाषितकण्ठपाठः, शास्त्रचर्चा, सामूहिकी चर्चा च वाग्वर्धिनी सभारूपेण कार्यते, येन छात्राणां तर्कशक्तिविकासः, प्रस्तुतीकरणक्षमता च संवर्धते। मदीयाः प्रणामाः। अहमस्मि श्रियों शर्मा। अत्र व्याकरणविद्याशाखायां कार्यरतोऽस्मि। चूडामणीकृतविधुर्वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः इति। अण्यन्तावस्थायाः कर्तुः अपरं नाम किमस्ति? व्यन्तावस्थायाः कर्तुः नाम प्रयोजककर्ता इति, अण्यन्तावस्थायाः कर्तुः नाम प्रयोज्यकर्ता इति। मोहन्धकारे भरिते हृदये मदीये मातः सदैव कुरुवासमुदारे भावे। चम्पूकाव्यस्य प्रणयनम् आचार्यदण्डिनः पूर्वमेव सञ्जाता, यतोहि आचार्यदण्डी स्वकीये काव्यादर्शे चम्पूकाव्यस्य सर्वप्रथमम् उल्लेखं कृतवान्। याने आसीत् गढ़वाली द्वयम्, याने आसीत् गढ़वाली द्वयम्, याने भवति शननन शननन, याने भवति शननन शननन, शननन शननन याने भवति, शननन शननन याने भवति। सः गणेशः, सः गणेशः, सः गणेशः, सः गणेशः, सः कः, एकं द्वे चत्वारि पञ्चाशत् सप्त अष्ट नवदश। नमस्कारं, मम नाम अंकुशः। अहं प्राक्शास्त्री प्रथमवर्षे पठामि। अस्मिन् परिसरे योगकृते नानाप्रकारेण नूतनपाठ्यक्रमाः प्रचलन्ति। फॉर एग्जाम्पल, आवर कैंपस इज रनिंग मॉडर्न करिकुलम ऑफ योगा इन MSc and BSc। नमो नमः। मम नाम मधु। अहं शास्त्री द्वितीयवर्षस्य साहित्यविभागीया छात्रा अस्मि। नमस्कारः, मम नाम दिगम्बरः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरघुनाथकीर्तिपरिसरस्य शास्त्री तृतीयवर्षस्य वेदविभागीय छात्रोऽस्मि। अस्मिन् परिसरे बहवः विषयाः पाठ्यन्ते, यथा वेदः, ज्योतिष, न्याय, व्याकरणं च। अत्र परम्परागतरूपेण वेदाध्ययनं क्रियते। अस्मिन् परिसरे प्रत्येक गुरुवासरे वाग्वर्धनी तथा च शास्त्रसञ्जीवनी सभा भवति, यस्यां सभायां बहवः छात्राः भागं गृह्णन्ति तथा च स्वस्य स्वस्य विषयान् सम्यक्तया स्थापयन्ति। नमो नमः। I am Kripa Arora of Prakshastri second year, currently studying in the Ved department of Sri Raghunath Kirti campus, Central Sanskrit University. Situated on the confluence of rivers Alaknanda and Bhagirathi, the students here are nurtured with knowledge of both Shastras and modern subjects. They are also provided with facilities such as hostel and food. The teachers and administration have always served as strong pillars for the students. As we all know, just like Vaisheshik Shastra, Tark Shastra also defines padarthas as sapta. Dravya Guna Karma Samanya Vishesh Samvaya and Abhav. There the first one, Dravyam, is also divided into 9 parts. So, the production and destruction of the Anitya Dravyas begins with Prithvi is shown in Nyaya Vaisheshika philosophy. So, in Nyaya Vaisheshika philosophy, 2 types of pralayas is accepted. The first one is Mahapralaya and the second one is Avantara Pralaya. परिसरद्वारा मध्ये मध्ये सामाजिककार्यक्रमाणां सञ्चालनं कार्यते।
एतेषां कार्यक्रमाणां लक्ष्यं समाजाय नवोन्नतदिशाप्रदानं वर्तते। वृक्षारोपणं, गङ्गास्वच्छता अभियानेन सह विशिष्टावसरे शोभायात्रा एवं रघुनाथमन्दिरे अन्यत्र स्थानीयतीर्थक्षेत्रे च वैदिकरीत्या अनुष्ठानादिकमपि परिसरेण सम्पाद्यते। सर्वकारस्य नमामि गङ्गे अभियानान्तर्गतं परिसरद्वारा प्रति शुक्रवासरं विशेषरूपेण गङ्गायाः आरार्तिक्यं समायोज्यते, यत्र न केवलं परिसरीयछात्राः अपि तु स्थानीयजनाः अपि सहर्षम् आगत्य भागं गृह्णन्ति। परिसरे अद्यावधि समायाताः विशिष्टातिथयः तद्यथा परमार्थनिकेतनात् स्वामी चिदानन्दस्वामी, डॉक्टर सत्यपाल सिंहः तत्कालीन केंद्रीय मानव संसाधन विकास राज्यमंत्री, तत्कालीन कुलपतयः आचार्य परमेश्वर नारायण शास्त्रिणः, पद्मश्रीः प्रीतम भरतवाणः, स्वामी रामदेवः, तत्कालीन राज्यपालाः महामहिम के पौल महोदयाः, श्री मंत्री प्रसाद नैथानी, तत्कालीन उत्तराखंड सर्वकारस्य शिक्षामन्त्रिणः आचार्य अरिंदम चक्रवर्ती महोदयः, आचार्य के.टी. सराव महोदयः, पद्मश्रीः अभिराज राजेंद्र मिश्र महोदयाः। भावी योजनाः: महर्षि सांदीपनी राष्ट्रीय वेद विद्या प्रतिष्ठानम् उज्जयिन्याः सहयोगेन परिसर पाठशालायाः सञ्चालनं, सर्वेषु विभागेषु वैदेशिकछात्राणां प्रवेशः, विभिन्नविषयाणाम् अल्पकालिकपाठ्यक्रमसञ्चालनं, परिसरीय भवनानाम्, उद्यानानां, मार्गाणां, प्रवेशद्वारादीनां नामकरणम् उत्तराखण्डस्य विभूतीनां नामभिः कर्तव्यम्। परिसरस्य 104 प्रक्रमपरिमितायां भित्तौ उत्तराखण्डस्य संस्कृतिं प्रदर्शयितुम् उत्तराखण्डस्य राज्यपर्यटनविभागेन सह अनुबन्धः कर्तव्यः। परिसरमध्ये सङ्ग्रहालयनिर्माणं, यत्र गढ़वाली एवं कुमाऊनी संस्कृतिसम्बन्धिनी प्रदर्शिनी व्यवस्थापनीया। ग्रीष्मकालीन पाठ्यक्रमसञ्चालनं, दूरवीक्षणयन्त्रैः सम्पन्नायाः प्रयोगशालायाः निर्माणेन परिसरीयछात्राणां, स्थानीयछात्राणां च खगोलीयविज्ञानं प्रति आकर्षणं संवर्धनीयम्। बद्रिकाश्रमधाम समित्या सह छात्रसौविध्यवर्धनाय अनुबन्धः कर्तव्यः। सहैव अन्यसंस्थाभिः सह परस्परसहयोगादिना छात्रविकासाय तादृशाः विकल्पाः अन्वेष्टव्याः, ये तावत् माननीयानां कुलपतीनाम् आचार्य श्रीनिवास वरखेड़ी महोदयानां नित्यसङ्कल्पे प्रतिबिम्बिताः भवन्ति। अस्माकं सङ्कल्पाः: संस्कृतमय वातावरणं, स्वच्छता जागरूकता, प्रादेशिकवनानां पुनः संस्थापनं, योगविज्ञानक्षेत्रे वैश्विकस्तरे प्रमुखसंस्थारूपेण प्रतिष्ठापितं कर्तव्यम्। समीपवर्ती ग्रामाणां संस्कृतग्रामं कर्तुं शास्त्रसम्मतशिक्षायाः एवं आधुनिकशिक्षायाः परस्परं समावेशः कर्तव्यः। भारतीयज्ञानपरम्परायाः वास्तविकं स्वरूपं वैश्विकस्तरे प्रतिष्ठापयितव्यम्। परिसरः अन्ताराष्ट्रीय योग केन्द्रं स्वशैक्षणिक कार्यक्रमे व्यवस्थापयितुं कृतसङ्कल्पो वर्तते। अत एव भाव्यान्ताराष्ट्रीय योग भवनस्यापि निर्माणम् अचिरादेव भविष्यति, यत्र न केवलं भारतीयाः अपि तु वैदेशिकापि छात्राः योगप्रशिक्षणं प्राप्स्यन्ति। विविधदेशेभ्यः आगतेन अन्ताराष्ट्रीय योगसमूहेन देवप्रयागस्य स्थानीयवातावरणम् अत्यन्तम् अनुकूलम् इति उक्तं। परितः नदीभिः वृक्षैश्च परिवेष्टितमिदं क्षेत्रं प्राकृतिकम् आध्यात्मिकं च महत्त्वं सम्पादयति। प्राकृतिकसौन्दर्येण पूर्णः परिसरोऽयं संस्कृतं संस्कृतिमभिलक्ष्य विश्वेस्मिन् स्वकीयं स्थानं निश्चिनोति, यत् कस्यचिदपि विश्वविद्यालयस्य नियमानुसारं स्वात्मानम् उपस्थापयति।
सर्वे